भुवनभवनपूर्णं भानुमानञ्जनाभं हरिरिवनकरैः प्राग्रश्मिजालैर्निरास मधुरपथकरावाः शान्तनैशाम्बुबाष्पाः सपदि विपुलरागाः स्वाभिसारात् प्रसन्नाः अरुणतरणिरत्यच्छाम्बरादिक्पुररन्ध्रीः स्मितसरसिजवक्त्राः स्वैः करैरालिलिङ्गेः प्रणतिरभसधूलीबद्धशोभाविशेषाः ददुरप्रकृतिमत्तां साधु जालान्तराप्ताः समयमुपनतं संवेदयन्तो वयस्य इव दशशतकेतोः केशवस्रावकाणाम् निहितमुचितमुच्चं योगपीठं प्रवुक्तुः परिषदि परितो मे सत्वराः सत्त्वबाजाः धृतमवसितकृत्यैर्धन्यसन्न्यासिवर्गैः श्रवणपरमकृत्यायोपतस्तु समेताः बभुरमलगुणानां शोभनाच्चादनानां मुररिपुनिलयानां हन्तवैदन्तिकीनां सपरि सुविवृतानामन्तरर्था धियां वा विविधकबलिकानां सञ्चयाः पत्रिकाणाम् अनतिविरलभावा अप्यानन्योन्यसङ्गा ऋजुतरततनाना पङ्क्तिसाम्याप्तशोभाः द्विरदतुरगदेश्या दूरतो वर्जितां ताः